त्रिविक्रम अष्टोत्तर शतनामस्तोत्रम्। त्रिविक्रमस्त्रिलोकेश त्रिदशादीपवन्दितः त्रिमूर्तिर्प्रथमो विष्णु त्रितादिमुनिपूजितः त्रिगुणातीतरूपश्च त्रिलोचनसमर्चितः त्रिजगन्नायकः श्रीमान् त्रिलोकातीतवैभवः दैत्यनिर्जितदेवार्ति भञ्जनोर्चितवैभवः श्रीकश्यपमनोभीष्ट पूरणाद्भुतकल्पकः अतिथिप्रेमवात्सल्य रसवर्धनपुत्रकः श्रवणद्वादशी पुण्य दिनाविर्भूतविग्रहः चतुर्वेदशिरोरत्न भूतदिव्यपदाम्बुजः निगमागमसंवेद्य सुजातावरविग्रहः करुणामृतसंवर्षी कालमेघः समप्रभः विद्युल्लता समोदीप्त दिव्यपीताम्बरावृतः रताङ्गभास्करोत्फुल्ल सुचारुवदनाम्बुजः करपङ्कजसंशोभी हंसभूतधरोत्तमः श्रीवत्सलाञ्छितोरस्कः कण्ठशोभितकौस्तुभः पीनायतभुजो देवो वैजयन्ती विभूषितः आकर्णचञ्चनयन संवर्धित दयारसः अत्यद्भुतस्वचारित्र प्रकटीकृतवैभवः पुरन्दरानुजो धीमान् उपेन्द्रपुरुषोत्तमः शिखियज्ञोपवीतिश्च ब्रह्मचारी च वामनः कृष्णाधिनधरः कृष्णः कर्णशोभितकुण्टलः महाबली महाराजा महितश्रीपदाम्बुजः पारमेष्ट्यादिवरदो भगवान् भक्तवत्सलः श्रियः पतिर्याचकश्च शरणागतवत्सलः सत्यप्रिय सत्यसन्धो मायामानवको हरिः शुक्रनेत्रहरो धीरः शुक्रकीर्तितवैभवः सूर्यचन्द्राक्षियुग्मश्च दिगन्तव्याप्तविग्रहः चरणाम्बुजविन्यास पवित्रीकृतभूतलः सत्यलोकपरिन्यस्त द्वितीयचरणाम्बुजः विश्वरूपधरो देवः पञ्चायुतधरो महान् बलिबन्धनलीलाकृत बलिमोचनतत्परः बलिवाक्यसत्यकारी च बलिपालनदीक्षितः महाबलिपरिन्यस्त स्वपादसरसीरुहः कमलासनपाणिस्त कमण्डलुजलार्चितः स्वपादतीर्थसंसिक्त पवित्रध्रुवमण्डलः चरणामृतसंसिक्त त्रिलोचनजटाभरः चरणोदकसम्बन्ध पवित्रीकृतभूतलः स्वपादतीर्थसुस्निग्ध सगरात्मज भस्मकः भागीरथकुलोद्धारी भक्ताभीष्टफलप्रदः ब्रह्मादिसुरसेव्यश्च प्रह्लादपरिपूजितः विन्ध्यावलीस्तुतो विश्ववन्द्यो विश्वनियामकः पातालकलितावास स्वभक्तद्वारपालकः त्रिदशैश्वर्यसन्धान सन्तोषित शचीपतिः सकलामरसन्दोह स्तूयमान चरित्रकः रोमशक्षेत्रनिलयो रमणीयमुखाम्बुजः
रोमशादिमुनिश्रेष्ठ साक्षात्कृतसुविग्रहः श्रीलोकनायिका देवी नायको लोकनायकः कलिहादिमहासूरी महिताद्भुतविक्रमः अपारकरुणासिन्धुर् अनन्तगुणसागरः अप्राकृतशरीरश्च प्रपन्नः परिपालकः परकालमहाभक्त वाक्पटुत्वप्रदायकः श्रीवैखानसशास्त्रोक्त पूजासुप्रीतमानसः गोविन्दो गोपिकानाथो गोदाकीर्तितविक्रमः कोदण्डपाणिः श्रीराम कौसल्यानन्दनप्रभुः कावेरीतीरनिलयः कमनीयमुखाम्बुजः श्रीभूमिनीलारमणः श्रुतभक्तः सुखप्रदः सम्राजत् पुष्कलावर्त विमाननिलयस्तथा शङ्खतीर्थसमीपस्थ चक्रतीर्थतटालयः अव्याजकरुणाकृष्ट प्रेमिकानन्ददायकः श्रीमत्त्रिविक्रमस्यैत नाम्नाम् अष्टोत्तरं शतम् कीर्तयन् प्रातरुद्धाय प्राप्नुयात् सर्वमङ्गलम् इति त्रिविक्रम अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।